आरम्भं कुर्मः। मङ्गलाचरणं कृतमस्ति, अतः पुनः समीचीनं। भगवान् प्रश्नं पृष्टवान् कुशलं वा इति। तदा ते सर्वे किम् उक्तवन्तः? सर्वं कुशलम् अकुशलं भवितुमेव नार्हति, किन्तु भूलोके एका नगरी अस्ति, तस्याः नाम किं? लङ्का इति नगरी अस्ति। तत्र राक्षसानाम् एकः राजा अस्ति, तस्य नाम किं? रावणः। तावदुक्तवन्तः। ततः किम् अग्रे इति चेत् अग्रिमं पद्यम्। अम्भोजसम्भवममुं बहुभिस्तपोभिः आराधयन् वरमवाप परैर्दुरापम् तस्मादशेषभुवनं निजशासनस्य लक्ष्यीकरोति रजनीचरचक्रवर्ती। अम्भोजसम्भवम् अमुं बहुभिः तपोभिः आराधयन् वरम् अवाप परैः दुरापं तस्मात् अशेषभुवनं निजशासनस्य लक्ष्यीकरोति रजनीचरचक्रवर्ती। इदानीं भगवतः विष्णोः समीपे कंप्लेंट कुर्वन्तः सन्ति। वस्तुतः किं सञ्जातम् इति चेत् तैः सह ब्रह्माण्डमपि नीतवन्तः सन्ति। प्रथमं सत्यलोकं गतवन्तः, अनन्तरं ब्रह्माण्डमपि स्वीकृत्य एव आगतवन्तः सन्ति। इदानीं वदन्तः सन्ति अस्माकं सर्वेषां कष्टस्य मूलं एषः एव इति। तद् न उक्तवन्तः, तद्वाक्यं न उक्तवन्तः। सः रावणः किं कृतवान् इति चेत् एतं ब्रह्माण्डम् अम्भोजसम्भवम् अमुम्, अमुं नाम एतम् इत्यर्थः। अदस् शब्दः अस्ति, असौ अमु अमी अमुम् इति द्वितीय एकवचनम्। एतं ब्रह्माण्डम् अमुम् अमुम् अम्भोजसम्भवम्, अम्भोजं कमलं, कमलसम्भवं। ब्रह्मा इत्युक्ते अन्यशब्दः आगतः, पश्यन्तु। इदानीम् अम्भोजसम्भवं नाम ब्रह्माण्डम् एनम् आराधितवान्। कथम् आराधितवान् इति चेत् बहुभिः तपोभिः। बहूनि तपांसि रावणः आचरितवान्, अनेकानि वर्षाणि यावत् बहुविधानि तपांसि कृतवान्। अतः बहुभिः तपोभिः आराधयन्, आराधनं कृत्वा सः आराधयन् अनन्तरं किं कृतवान्? वरमवाप। कः दत्तवान् वरम् इति चेत् एषः एव दत्तवान्। अतः वदन्नस्ति एनं ब्रह्माण्डं बहुभिः तपोभिः आराधयन् वरमवाप। कीदृशं वरम् इति चेत् परैः दुरापम्। अन्ये सर्वे तादृशं वरं प्राप्तुं न शक्नुवन्ति। दुःखेन आप्तुं योग्यं दुरापम् इत्युक्ते सुलभतया तादृशं वरं जनाः प्राप्तुं न शक्नुवन्ति। रावणः कीदृशं वरं प्राप्तवान्? मम मारणं कर्तुं देवाः, दानवाः, दैत्याः, यक्षाः, गन्धर्वाः, किन्नराः, किंपुरुषाः केऽपि समर्थाः न भवेयुः। सामान्याः केऽपि जनाः मां मारयितुं समर्थाः न भवेयुः इति वरं प्राप्तवान्। तदा मनुष्याणां विषये किं चिन्तितवान्? मानवास्तु दुर्बलाः, अतः मनुष्यं विना अन्ये केऽपि मां मारयितुं समर्थाः न भवेयुः इति सः वरं प्राप्तवान्। सः वरः अन्यैः प्राप्तुं शक्यते वा? परैः दुरापः, दुःखेन प्राप्तुं योग्यः दुरापः। अतः परैः दुरापं वरं सः अवाप। अवाप नाम प्राप्तवान्, अवाप सः प्राप्तवान्। परैः दुरापं वरं सः अवाप। अमुम् अम्भोजसम्भवं बहुभिः तपोभिः आराधयन् परैः दुरापं वरम् अवाप। अनन्तरं तस्मादनन्तरं, तस्मात् कारणात् किं करोति इति चेत् इदानीं सर्वत्र सः शासनं करोति।
तस्य शासनस्य लक्ष्यं किम् इति चेत् तस्य शासनप्रदेशः लक्ष्यीभूतः प्रदेशः कियान् इति चेत् भूलोकः केवलं न स्वर्गलोकः केवलं न सम्पूर्णं भवनमेव त्रिभुवनमेव स किं करोति इति चेत् तस्मात् अशेषभुवनं सम्पूर्णं भुवनं भुवनम् इति वदति चेत् सर्वं भूलोकः केवलम् इति पातालं स्वर्गः इत्यादिकं सर्वम् आगतं भुवनमेव अतः अशेषभुवनमपि स्वस्य शासनस्य लक्ष्यं करोति लक्ष्यीकरोति त्रिभुवनमपि अतः भुवनम् अखण्डं भुवनं सम्पूर्णम् अशेषभुवनमपि स्वस्य शासनस्य लक्ष्यीकरोति अतः रावणः कियत्पर्यन्तं शासनं करोति केवलं भूलोके केवलं स्वर्गे इत्यादि नास्त्येव अशेषभुवनमेव स्वस्य शासनस्य लक्ष्यं करोति कथं लक्ष्यीकरोति अशेषभुवनं निजशासनस्य नाम स्वस्य शासनस्य अतः सर्वत्रापि अहं शासनं कर्तुं शक्नोमि इति सः चिन्तयति इदानीं किमस्ति अस्माकं भारतस्य प्रधानमन्त्री एव चेदपि भारते शासनस्य समग्रं भारतं तस्य शासनस्य लक्ष्यमस्ति किन्तु किञ्चित् पार्श्वे श्रीलङ्कां गच्छति चेत् एतस्य शासनस्य लक्ष्यं तद् न अतः रावणस्य शासनस्य लक्ष्यं किमिति चेत् अशेषं भुवनमेव अस्ति सम्पूर्णं भुवनमेव सः स्वस्य शासनस्य लक्ष्यं करोति अतः इदानीम् अन्वयः एवम् अमुम् अम्भोजसम्भवं बहुभिः तपोभिः आराधयन् परैः दुरापं वरम् अवाप एकं वाक्यं समाप्तं द्वितीयं वाक्यम् अनन्तरं तस्मात् अशेषभुवनं निजशासनस्य लक्ष्यीकरोति कः रजनीचरचक्रवर्ती रजनीचराणां राजा चक्रवर्ती रावणः एवं कुर्वन् अस्ति सर्वत्र सः एव शासनं कुर्वन् अस्ति अन्यः कोऽपि राजा नास्ति तादृशी स्थितिरस्ति सरलमस्ति इदं पद्यं इत्युक्ते वरः कीदृशः इति चेत् परैः दुरापः अन्ये प्राप्तुं न शक्नुवन्ति अकस्मात् शक्नुवन्ति चेदपि बहु कष्टेन प्राप्तुं शक्नुवन्ति 100 वर्षाणि तपः कृत्वा प्राप्नुयुः अन्ये दुरापं दुःखेन प्राप्तुं योग्यं दुरापं वरं प्राप्य दुरापौ दुरापाः इति भवन्ति अत्र दुरापं वरं प्राप्य इत्यर्थः किल लक्ष्यीकरोति तस्य शासनस्य लक्ष्यं किं टार्गेट् इति उच्यते वा शासनस्य लक्ष्यं कियत् इति चेत् सम्पूर्णं भुवनमेव शासनस्य लक्ष्यम् अस्ति तथा करोति लक्ष्यीकरोति कथं पठामः एकवारम् अम्भोजसम्भवमुं बहुभिस्तपोभिः आराधयन् वरमवाप परैर्दुरापम् तस्मादशेषभुवनं निजशासनस्य लक्ष्यीकरोति रजनीचरचक्रवर्ती एवं रावणनामकः कश्चन अस्ति सः इदानीं सर्वमपि भुवनं सः स्वायत्तीकृतवान् अस्ति तत्र शासनं कुर्वन् अस्ति सः तेन वयं पराधीना इव भवामः गद्यम् आगतमस्ति सुदीर्घं गद्यमस्ति अग्रे तेन रावणेन इदानीं पराधीनाः जाताः पराधीनाः अस्वतन्त्राः स्वतन्त्राः न स्मः वयमिदानीं पराधीनाः स्मः पराधीनाः इव स्मः इत्युक्ते पूर्णतः न किञ्चित् स्वातन्त्र्यमस्ति अस्माकं किञ्चित् अत्यल्पं तद् कथम् इति अग्रे वदति तेन वयम् इदानीं पराधीनाः इव भवामः स्वाधीनाः इव न स्मः पराधीनाः इव भवामः ज्ञायते किल तेन वयं पराधीनाः इव भवामः तथा हि
अग्रे इदानीं वदति वयं सर्वे पराधीनाः स्मः। कथं वयं पराधीनाः स्मः इति चेत् अहं देवेन्द्रः अहमपि पराधीनः, सूर्यः पराधीनः, चन्द्रः पराधीनः, अग्निः पराधीनः इति दीर्घं वर्णनं करोति। किन्तु बहूनां वर्णनं न करोति, चतुर्णां वर्णनं करोति, किन्तु तदेव सुदीर्घमस्ति। चिन्ता करणीया नास्ति। प्रथमं वदति सः सूर्यस्य विषये सः वदन् अस्ति। सोऽयं कदाचित् क्रीडाधराधरमारुह्य सावरोधवधूजनः चरणाभ्यां सञ्चरेत चेत् आगमिष्यत्याग इति अनाविष्कृतातपो भयेन भगवान् सहस्रभानुरपि संकुचितभानुरेव तत्सानूनि नूनं संश्रयते। पदविभागं करोमि, जागरूकतया पश्यन्तु। सः अयं कदाचित् क्रीडाधराधरम् आरुह्य सावरोधवधूजनः चरणाभ्यां सञ्चरेत चेत् आगमिष्यति आगः। त्याग नास्ति, आगमिष्यति आगः, आगमिष्यत्याग, त्याग इति शब्दः नास्ति, आगमिष्यति आगः इति अनाविष्कृतातपः भयेन भगवान् सहस्रभानुः अपि संकुचितभानुः एव तत्सानूनि नूनं संश्रयते। अर्थं वदामि। प्रथमम्, अयं रावणः सर्वदापि दिग्विजयार्थं गच्छति, सर्वत्र गच्छति किल, युद्धं करोति, दिग्विजयं कृत्वा आगच्छति। मध्ये कदाचित् किञ्चिदिव विश्रामं प्राप्तुम् इच्छति चेत् तदा सः लङ्काम् आगच्छति। लङ्कां यदा आगच्छति तत्र लीलाः, विनोदाः, क्रीडाः इत्यादिकं करोति। कुत्र करोति इति चेत् तदर्थमेव एकः पर्वतः निर्मितः अस्ति, क्रीडापर्वतः इत्युच्यते। इदानीं कुत्रचित् भवति क्रीडापर्वताः भवन्ति, इत्युक्ते पर्वतम् एकं निर्मितमस्ति, तद् वस्तुतः प्राकृतिकः पर्वतः नास्ति, क्रीडार्थं निर्मितः कश्चन पर्वतः अस्ति। रावणः कुत्र गच्छति इति चेत् क्रीडापर्वतं गच्छति। एकः एव न गच्छति, अवरोधवधूजनान् अपि नयति। अवरोधः इत्यस्य अन्तःपुरम् इत्यर्थः। अन्तःपुरस्य वधूजनान्, अन्तःपुरे याः स्त्रियः सन्ति, पत्न्यः सन्ति, ताः सर्वाः स्वीकृत्य सः क्रीडाधराधरं गच्छति। धराधरः नाम पर्वतः इत्यर्थः। पुनः एकैकस्य शब्दस्य अर्थं वदामि, इदानीं केवलं विषयं जानन्तु। सः किं करोति इति चेत् क्रीडापर्वतम् आरोहति। यदा क्रीडापर्वतम् आरोहति, अवतरति, क्रीडां करोति, तदा रावणस्य किञ्चित् श्रान्तिः भवति। तदा सूर्यः यदि सम्यक् प्रकाशं ददाति, प्रखरान् किरणान् प्रेषयति चेत् रावणस्य कोपः भवति। कोपः भवति इति कृत्वा सूर्यः सहस्रभानुः, वस्तुतः सः सहस्रकिरणः, सूर्यस्य सहस्रकिरणाः सन्ति, सोऽपि इदानीं सङ्कुचितभानुः, कांश्चिदेव किरणान् प्रेषयति। किमर्थमिति रावणस्य पीडा न भवेत्। रावणस्य पीडा भवति चेत् अपराधः भवति इति मत्वा सः अयं सूर्यः किं करोति इति चेत् सहस्रभानुरपि सङ्कुचितभानुः अस्ति। सूर्यस्य एषा दुर्गतिः आगता अस्ति इति वदन्नस्ति। क्रमशः एकैकं शब्दं पश्यामः इदानीं। सोऽयं रावणः, सः अयं रावणः, यः रजनीचरचक्रवर्ती अस्ति, यः ब्रह्मणः सकाशात् वरं प्राप्तवान्, सः अयं रावणः। सोऽयं कदाचित्, सर्वदा न, कदाचित् कदाचित् क्रीडाधराधरमारुह्य, धराधरः भूधरः नाम पर्वतः इत्यर्थः।
क्रीडापर्वतः क्रीडाधराधरः नाम क्रीडानिमित्तं निर्मितः पर्वतः क्रीडाधराधरः क्रीडाधराधरम् आरुह्य तस्य आरोहणं कृत्वा कः सः एकः एव न स अवरोधवधूजनः अवरोधः नाम अन्तःपुरम् ಅಂತಃಪುರಸ್ಯ ವಧೂಜನಾಃ ಸರ್ವೇ ತೇನ ಸಹಿತಾಃ ಸಂತಿ ಅತಃ ಅವರೋಧ ವಧೂಜನ ಸಹಿತಃ ಸಹ ರಾವಣಃ ಕರ್ತೃಪದಂ ಏಕಮೇವ ಅಸ್ತಿ ಸಾವರೋಧ ವಧೂಜನಃ ರಾವಣಃ ಇತ್ಯುಕ್ತೆ ಅಂತಃಪುರಸ್ತ್ರೀಭಿಃ ಸಹಿತಃ ರಾವಣಃ ಸಾವರೋಧ ವಧೂಜನಃ ಸಹ ಕದಾಚಿತ್ ಚರಣಾಭ್ಯಾಂ ಸಂಚರೇತ ಚೇತ್ ರಾವಣಃ ಅನ್ಯತ್ರ ಕುತ್ರಾಪಿ ಸಂಚರತಿ ಚೇತ್ ಚರಣಾಭ್ಯಾಂ ನ ಸಂಚರತಿ ಕಿಮರ್ಥಂ ಪುಷ್ಪಕವಿಮಾನಮಸ್ತಿ ಯತ್ರ ಕುತ್ರಾಪಿ ಗन्तುम् ಇಚ್ಛತಿ ಚೇತ್ ವಿಮಾನಾನ್ ಗಚ್ಚತಿ ಪಾದಾಭ್ಯಾಂ ಚಲತಿ ಚೇತ್ ಕುತ್ರ ಅತ್ರ ಕೇವಲಂ ಕ್ರೀಡಾಧರಾಧರಂ ಆರೋಹತಿ ತತ್ರ ಅವತರತಿ ತದ್ ಕರೋತಿ ಸಹ ಚರಣಾಭ್ಯಾಂ ಯದಾ ಸಂಚರತಿ ತದಾ ಸಂಚರೇತ ಚೇತ್ ಸಂಚಾರಂ ಕರೋತಿ ಚೇತ್ ತದಾ ಸಂಚರೇತ ಚೇತ್ ತದಾ ಆಗಮಿಷ್ಯತಿ ಆಗಹ ಇತಿ ತದಾ ಸೂರ್ಯಕಿರಣಾಃ ತದುಪರಿ ಪತಂತಿ ಚೇತ್ ರಾವಣಸ್ಯ ಕೋಪಃ ಭವತಿ ಅತಃ ಮಯಾ ಆಗಹ ಕೃತಂ ಭವತಿ ಆಗಹ ಇತ್ಯಸ್ಯ ಅಪರಾಧಃ ಇತ್ಯರ್ಥಃ ಆಗಹ ಅಪರಾಧಃ ಅಪರಾಧಃ ಆಗಮಿಷ್ಯತಿ किं करोति चेत् सर्वान् किरणान् प्रसारयति चेत् अपराधः भवति आगमिष्यति आगः इत्यस्य अर्थः अपराधः भवति इति चिन्तयित्वा आगमिष्यति आगः इति सूर्यः किं करोति आतपं न आविष्करोति अनाविष्कृत आतपः आतपं न आविष्करोति आतपस्य प्रसारं न करोति अनाविष्कृत आतपः भूत्वा आतपः ज्ञायते किल आतपम् आविष्करोति उत्पादयति न उत्पादयति अनाविष्कृत आतपः सः कथं भयेन भगवान् सहस्रभानुरपि एषः सहस्रभानुः भगवान् सोऽपि इदानीं सङ्कुचितभानुः एव सङ्कुचितकिरणः एव सः इदानीं तथा भूत्वा सः किं करोति तत्सानूनि तस्य पर्वतस्य सानुप्रदेशान् सानुप्रदेशे तादृशप्रदेशाः भवन्ति किल तानुप्रदेशान् तत्र सः आश्रित्य तिष्ठति इत्युक्ते पर्वतस्य एकस्मिन् पार्श्वे सूर्यः तिष्ठति सम्यक् प्रखरकिरणान् सः न ददाति सङ्कुचितभानुः भूत्वा आतपमपि अत्यन्तं न्यूनतया तस्य उपरि पातयति एवं सूर्यः अस्ति इति इदानीं पश्यन्तु सोऽयं कदाचित् क्रीडाधराधरं क्रीडापर्वतम् आरुह्य कीदृशस्तन् सावरोधवधूजनः अवरोधवधूजनैः सहितः चरणाभ्यां सञ्चरेत चेत् चरणाभ्यां कदाचित् भ्रमणं करोति चेत् तदा सूर्यकिरणप्रसारः भवति चेत् आगः आगमिष्यति इति आगमिष्यत्यागः इत्यस्ति किल आगः आगमिष्यति अपराधः कृतः भवति इति मत्वा अनाविष्कृतातपः आतपम् अनाविष्कृत्य भयेन भीत्या भगवान् सहस्रभानुरपि सूर्यः सहस्रभानुः सोऽपि सङ्कुचितभानुः एव भूत्वा किं करोति तत्सानूनि तस्य पर्वतस्य सानुप्रदेशान् सानुप्रदेशः इत्युक्ते पर्वतस्य उपरि अपि न एषः भागः भवति किल तत् सानुप्रदेशः इति कथ्यते तानि सानुप्रदेशानि आश्रयते संश्रयते आश्रयते नूनं निश्चयेन तत्र तिष्ठति इत्यर्थः संश्रयते स्पष्टमभवत् वा सानुप्रदेशस्य इंग्लिश् भाषे किं वक्तव्यं स्लोप् प्रदेशः पर्वतस्य स्लोप् प्रदेशः भवति किल तद् आश्रयते आश्रयते तत्र आश्रित्य तिष्ठति सूर्यः तत्र तिष्ठति अतः सूर्यः यः अत्यन्तं प्रचण्डः इति सर्वे वदामः तस्य एषा दुर्गतिः अस्ति इत्यर्थः हो विवाहितपुरुषः तथा भवत्याः पतिः तथैव अत्रैव अस्ति वा
ए बाबा हो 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 मम तु परिस्थितिः तथा नास्ति पत्नी अत्र नास्ति अतः अहं धैर्येण वक्तुं शक्नोमि तर्हि स्पष्टं ज्ञातम् अभवत् किल एकवारं वेगेन पठामः तथा हि सोऽयं कदाचित् क्रीडाधराधरमारुह्य सावरोधवधूजनश्चरणाभ्यां सञ्चरेत चेदागमिष्यत्याग इति अनाविष्कृतातपोभयेन भगवान् सहस्रभानुरपि संकुचितभानुरेव तत्सानूनि नूनं संशयते अत्र सहस्रभानुः इत्यस्ति किल भानुशब्दस्य सूर्यः इति अर्थः प्रसिद्धः अत्र भानुशब्दस्य किरणः इत्यर्थः सहस्रभानुरपि सहस्रकिरणोऽपि सः संकुचितकिरणः भवति इदानीं पश्यन्तु चम्पूरामायणस्य एकम् अतिदीर्घं गद्यमस्ति इदानीम् एकं वाक्यमस्ति इदानीं पश्यन्तु कस्य परिस्थितिः वर्ण्यते इदानीम् इति चेत् चन्द्रस्य स्थितिः का अस्ति इति वर्णनं कृतमस्ति किञ्चित् जागरूकतया पठनीयम् एकः एव शब्दः तावत् दीर्घः अस्ति मध्ये विद्यमानः पठामः एष मृगाङ्कोऽपि मृगयायासपरिश्रान्तिविश्रान्त्यै ससम्भ्रमं न मज्जनपरिवृते मज्जनगृहाभिमुखे दशमुखे तत्रत्यविचित्रतर शातकुम्भस्तम्भाग्र प्रत्यग्रप्रत्युप्त स्फटिकशिलाशालभञ्जिकापुञ्ज करतलकलित निजोपलमय कलशमुखाच्छाच्छाम् अविच्छिन्न धारामम्बुधाराम् निजकराभिमर्शादापादयन् तस्य प्रसादपिशुनानां शुनासीरचिरकाङ्क्षितानां विंशतिविधवीक्षणानां क्षणमात्रं पात्रं भवति पदविभागोऽपि क्लेशाय अस्ति तथापि एकवारं वदामि एषः मृगाङ्कः अपि मृगयायासपरिश्रान्तिविश्रान्त्यै ससम्भ्रमं न मज्जनपरिवृते मज्जनगृहाभिमुखे दशमुखे तत्रत्यविचित्रतरशातकुम्भस्तम्भाग्रप्रत्यग्रप्रत्युप्तस्फटिकशिलाशालभञ्जिकापुञ्जकरतलकलितनिजोपलमयकलशमुखाच्छाच्छाम् अविच्छिन्नधाराम् अम्बुधारां निजकराभिमर्शात् आपादयन् तस्य प्रसादपिशुनानां शुनासीरचिरकाङ्क्षितानां विंशतिविधवीक्षणानां क्षणमात्रं पात्रं भवति शिरोवेदना उत्पन्ना वा इदानीं पुस्तकम् अधस्थापयन्तु एकवारं शृण्वन्तु अर्थः प्रथमं ज्ञातः चेत् अनन्तरं ज्ञातुं शक्यते इदानीं किं वदति इत्युक्ते सूर्यस्य एतादृशी दुरवस्था अस्ति चन्द्रस्य का स्थितिः इति चेत् रावणः कदाचित् यदा नगरे तिष्ठति तदा मृगयार्थं गच्छति
मृगय आखेटकः आखेटकनिमित्तं सा गच्छति तदा तु रथेन गच्छति कदाचित् पद्भ्यां गच्छति सर्वम् अरण्ये सर्वत्र भ्रमणं करोति भ्रमणं कृत्वा आखेटकं कृत्वा यदा आगच्छति अत्यन्तं स्वेदः भवति शरीरे तदा तस्य खेदः भवति खेदस्य उपशमनं कथं करणीयम् अस्माकं सम्यक् स्वेदः भवति चेत् वयं किं कुर्मः सामान्यतः स्नानं कुर्मः अतः रावणः स्नानं कर्तुं स्नानगृहं गच्छति स्नानगृहगमनसमयेपि रावणः सामान्यः न सर्वे जनाः तं परितः स्थित्वा नमनं कुर्वन्तः भवन्ति नमस्कारः नमस्कारः इति तन्नमज्जनाः नाम नमन्तः जनाः तैः परिवृतः भवति रावणः अत्यन्त VIP भवति चेत् तस्य समयेव न भवति नाम अतः तस्य तं परितः सर्वदापि जनाः भवन्ति इदानीं नमज्जनैः परिवृतः भवति सः अतः तथा भूत्वा रावणः स्नानगृहं गच्छति रावणस्य स्नानगृहं कीदृशमस्ति इति चेत् तत्र विचित्राः स्तम्भाः सन्ति ते स्तम्भाः कैः निर्मिताः इति चेत् सुवर्णमयाः स्तम्भाः सुवर्णेन निर्मिताः स्तम्भाः स्नानगृहे भित्तिः तस्य स्तम्भः न मध्ये मध्ये स्तम्भाः निर्मिताः सन्ति विचित्राः स्तम्भाः सुवर्णमयाः स्तम्भाः सन्ति स्तम्भानाम् उपरि भागे स्फटिकशिलाशालभञ्जिकाः शालभञ्जिकाः विग्रहाः सुन्दर्यः मूर्तयः अत्रैव पुरतः ह्यः महोदय मां नीत्वा दर्शितवान् अत्र सुन्दर्यः मूर्तयः सन्ति तादृश्याः शालभञ्जिकाः सन्ति कैः निर्मिताः स्फटिकशिलाशालभञ्जिकाः सन्ति तासां शालभञ्जिकानां हस्ते किमस्ति चेत् घटः अस्ति सुन्दरः घटः अस्ति ते घटाः कैः निर्मिताः इति चेत् चन्द्रकान्तशिलया निर्मिताः घटाः सन्ति चन्द्रकान्तशिलायाः वैशिष्ट्यम् एकमस्ति किमिति चेत् यदा चन्द्रस्य किरणाः तदुपरि पतन्ति ततः जलं निस्सरति चन्द्रकान्तशिला अस्ति किल तस्य वैशिष्ट्यं चन्द्रकान्तशिलायाः उपरि यदा चन्द्रकिरणाः पतन्ति तदा ततः जलं निस्सरति अनेन कल्पनां कुर्वन्तु रावणस्य गृहस्य स्नानगृहे बहवः स्तम्भाः सन्ति स्तम्भानाम् उपरि शालभञ्जिकाः सन्ति शालभञ्जिकानां हस्तेषु घटाः सन्ति कीदृशाः घटाः इति चेत् चन्द्रकान्तशिलया निर्मिताः घटाः तैः ततः चन्द्रस्य किरणाः पतन्ति चेत् जलं निस्सरति कीदृशं जलं शीतलं जलं रावणः इदेन मृगयास परिश्रान्तः अस्ति यदा अत्यन्तं परिश्रमः भवति कीदृशं जलम् आवश्यकं शीतलं जलम् आवश्यकं यदा रावणः आगच्छति तत्र पश्यति तदा चन्द्रः किरणान् प्रसारयति कुत्र प्रसारयति घटानाम् उपरि यदा घटानाम् उपरि चन्द्रः किरणं प्रसादयति तदा सम्यक् जलं बहिरागच्छति अन्यत्र किञ्चित् शीतजलमपि स्यात् उष्णजलमपि स्यात् एते शीतजलाः पतन्ति अतः रावणस्य स्नानार्थम् उत्तमं शीतजलं कल्पितमभवत् तदा रावणः सन्तोषेण कः कृतवान् इति पश्यति चन्द्रः इति जानाति क्षणमात्रं चन्द्रं पश्यति सः क्षणमात्रं तेन चन्द्रः अहं धन्यः इति चिन्तयति क्षणमात्रं पात्रं भवति रावणस्य दृष्टिः कीदृशी दृष्टिः इति चेत् यां दृष्टिं प्राप्तुं देवेन्द्रः चिरकालात् प्रतीक्षमाणः अस्ति तां दृष्टिं तस्याः दृष्टेः क्षणमात्रं पात्रं भवति एकक्षणमात्रं रावणः चन्द्रे दृष्टिं करोति चन्द्रस्य स्थितिः एतादृशी अस्ति इदानीं पश्यामः क्रमशः एषः एव अर्थः अत्र अस्ति शब्दचमत्कारः सुन्दराः शब्दाः सन्ति कठिनम् इत्युक्ते समस्तं पदमस्ति क्रमशः अर्थं वदामि अवगच्छन्तु पश्यन्तु एषः मृगाङ्कः अपि मृगाङ्कः चन्द्रः चन्द्रस्य शरीरे मृगस्य चिह्नमस्ति अतः सः मृगाङ्कः एष मृगाङ्कोऽपि मृगयायासपरिश्रान्तिविश्रान्त्यै रावणः मृगयां गच्छति मृगयायाम् आयासः भवति आयासः मृगयायासः भवति
तस्य परिश्रान्त्यै, तस्य विश्रान्तिं कर्तुम् इच्छति, परिश्रान्तिं नेतुम् इच्छति, तस्य विश्रान्तिं कर्तुम् इच्छति। मृगयायासपरिश्रान्तेः विश्रान्तेः निमित्तं विश्रान्त्यै सः कुत्र गच्छति? मज्जनगृहाभिमुखः भवति। मज्जनगृहं स्नानगृहं। तदा कीदृशः इति चेत् नमज्जनपरिवृते। नमज्जनाः, नमन्तः जनाः, ये जनाः नमस्कुर्वन्ति ते नमज्जनाः। नमज्जनाः इति एकः शब्दः। नमज्जनपरिवृतः मज्जनगृहाभिमुखः। पश्यन्तु, नमज्जन इति शब्दः अस्ति, अनन्तरं मज्जनशब्दः अस्ति, अर्थः भिन्नः भिन्नः। नमज्जनः नाम नमन्तः जनाः, नमज्जनाः। नमज्जनैः परिवृतः, वन हू सराउंडेड बाय, ते नमन्तः जनाः, नमज्जनाः, तादृशः। नमज्जनैः परिवृतः सः मज्जनगृहाभिमुखः भवति। स्नानगृहाभिमुखं यदा गच्छति तदा मज्जनगृहाभिमुखे दशमुखे, अभिमुखं दशमुखः गच्छति। मुखशब्दं पुनः पुनः प्रयुक्तवान् अस्ति। मज्जनगृहाभिमुखे दशमुखे एकः शब्दः अस्ति। संस्कृतछात्राः संस्कृत कालेज् मध्ये चम्पूरामायणं किञ्चित् पठन्ति। कथमपि एतद् बहु प्रयत्नेन कण्ठस्थं कुर्वन्ति। चम्पूरामायणस्य इदं गद्यं कुत्रचित् कार्यक्रमेषु भोजनादिषु कुत्रचित् चूर्णिकाकथनम् इति वदन्ति। भोजनसमये श्लोककथनम् इत्यादिकं भवति। तत्र एते संस्कृतबालाः स्वकीयं पराक्रमं प्रदर्शयितुं चम्पूरामायणस्य गद्यं वदन्ति। एकं वाक्यं वदन्ति चेत् एतद् तत्रत्य विचित्रतरशातकुम्भस्तम्भाग्रप्रत्यग्रप्रत्युप्तस्फटिकशिलाशालभञ्जिका पुञ्जकरतलकलितनिजौपलमयकलशमुखाच्छाच्छा। एकं शब्दं वक्तुं सम्पूर्णः श्वासः आवश्यकः, तावद् दीर्घं। भवत्यः अपि सम्यक् कण्ठस्थं कर्तुम् अर्हन्ति, कुर्वन्तु अवश्यं निश्चयेन। किं वदति इति चेत् मज्जनगृहाभिमुखे दशमुखे तत्रत्यं नाम तत्र स्थितं, तत्र भवं, तत्रत्यं। तत्रत्यं किमस्ति इति चेत् विचित्रतर शातकुम्भस्तम्भाः। शातकुम्भशब्दस्य सुवर्णम् इत्यर्थः। शातकुम्भं हेमम् अथवा हेम अथवा सुवर्णम् इत्यर्थः। शातकुम्भस्तम्भाः सन्ति। ते कीदृशाः इति चेत् विचित्रतराः स्तम्भाः। इत्युक्ते साक्षात् एकः तथा नास्ति, विचित्रतराः सन्ति। चित्रविचित्राः स्तम्भाः सन्ति। विचित्रतराः शातकुम्भस्तम्भाः सन्ति। तत्रत्याः तत्र विद्यमानाः विचित्रतराः शातकुम्भस्तम्भाः सन्ति। तेषाम् अग्रभागे स्तम्भाग्र, स्तम्भानाम् अग्रभागे, स्तम्भस्य अग्रभागः नाम उपरि इत्यर्थः। स्तम्भस्य अग्रभागे तत्र प्रत्युप्ताः सन्ति। प्रत्युप्ताः नाम कीलिताः, फिक्स् कृताः इत्यर्थः। प्रत्युप्ताः कदा इति चेत् प्रत्यग्रं। प्रत्यग्रं नाम फ्रेश् इत्यर्थः। प्रत्यग्रम् इदमिदानीं फिक्स् कृतमस्ति। रावणः अद्य स्नानार्थं गच्छति इत्युक्ते अद्य प्रातःकाले सर्वां व्यवस्थां कल्पितवन्तः। वयमपि कदाचित् कुर्मः किल, अतिथयः गृहम् आगच्छन्ति इत्यस्ति चेत् आगमनात् पूर्वं सर्वां व्यवस्थां सम्यक् कुर्मः। तथैव रावणः स्नानार्थम् आगच्छति इति कृत्वा इदमिदानीं प्रत्यग्रतया कीलितवन्तः सन्ति। प्रत्युप्तं कीलितं फिक्स् कृतम् इत्यर्थः। प्रत्यग्रप्रत्युप्ताः सन्ति। काः प्रत्युप्ताः सन्ति इति चेत् स्फटिकशिलाशालभञ्जिकाः। शालभञ्जिका विग्रहः, मूर्तिः इत्यर्थः। कया निर्मिताः? स्फटिकशिलया निर्मिताः। स्फटिकशिलाशालभञ्जिकाः। स्फटिकं, स्फटिकस्य मालां धरन्ति, अत्यन्तं स्वच्छं भवति, श्वेतवर्णं। स्फटिकशिलाशालभञ्जिकाः प्रत्युब्धाः सन्ति। प्रत्युब्धाः नाम कीलिताः सन्ति। इत्युक्ते सुवर्णवर्णस्तम्भं निर्माय तस्य स्तम्भस्य उपरि स्फटिकशिलाशालभञ्जिकां तत्र फिक्स् कृतवन्तः सन्ति। प्रत्युप्ताः सन्ति प्रत्यग्रतया। तद् प्रत्यग्रतया किमर्थम् इति चेत् चन्द्रकान्तमणिः इत्यादि आरम्भे बहु जलं ददाति। प्रत्यग्रतया अस्ति चेत् बहु जलं ददाति। तदं प्रत्यग्रं प्रत्युप्ताः सन्ति
स्फटिकशिलाशालभञ्जिकाः तापि हि स्फटिकशिलाशालभञ्जिकानां पुञ्जं पुञ्जं नाम समूहः एकः न अनेके विग्रहाः सन्ति स्फटिकशिलाशालभञ्जिका पुञ्जम् अस्ति तत्र सर्वत्रापि करतलकलितं करतले गृहीतम् अस्ति कलितं गृहीतं करतलकलितं हस्तेन गृहीतं स्फटिकशिलाशालभञ्जिका अस्ति शालभञ्जिकायाः करतले घटः नीतः अस्ति करतलकलितम् अस्ति करतलकलितं निजोपलमयम् उपलः नाम शिला निजोपलः नाम इदानीं चन्द्रस्य विषये वदन्नस्ति चन्द्रकान्तशिला निजोपल नाम अत्र चन्द्रकान्तशिला इत्यर्थः निजोपलमय इत्युक्ते चन्द्रशिलामय चन्द्रकान्तशिलामय कलशमुखात् स्फटिकशिलाशालभञ्जिका अस्ति तासां शालभञ्जिकानां करतले घटः अस्ति कीदृशः घटः इति चेत् चन्द्रकान्तशिला निर्मिता चन्द्रकान्तशिला इत्यर्थे कः शब्दः अस्ति निजोपलमय चन्द्रकान्तशिलामय कलशम् अस्ति तस्य मुखात् अच्छाच्छां हिन्दीभाषायाम् अच्छा अच्छा इति वदन्ति किल संस्कृतभाषायामपि अच्छा अस्ति अच्छा शब्दस्य स्वच्छम् इत्यर्थः अम्बुधारा जलप्रवाहः भवति अम्बुधारा कीदृशी अम्बुधारा अच्छाच्छा अत्यन्तं स्वच्छ इत्यर्थः अच्छाच्छाम् अविच्छिन्नाम् अम्बुधाराम् अम्बुधारा यदा आगच्छति मध्ये विच्छेदः भवति चेत् महानगरेषु कार्पोरेशन् नलिकासु स्नानं कर्तुम् आरम्भं कुर्मः जलम् आगच्छति मध्ये स्थगिता भवति तथा न भवति निरन्तरम् अविच्छिन्ना अम्बुधारा अस्ति विच्छेदः यथा न स्यात् तथा अविच्छिन्नाम् अम्बुधारां कथं करोति इति चेत् चन्द्रः निजकराभिमर्शात् स्वकीयकिरणानां स्पर्शात् पूर्वमुक्तमस्ति चन्द्रकान्तशिला कदा जलं स्रावयति इति चेत् चन्द्रस्य किरणाः पतन्ति चेत् अतः चन्द्रः स्वकिरणैः निजकराभिमर्शात् अत्र करशब्दस्य किरणम् इत्यर्थः स्वकिरणस्पर्शात् निजकराभिमर्शात् स्वकिरणानां स्पर्शात् आपादयन् भवति स उत्पादयन् भवति सो अम्बुधारां जलधारां कः उत्पादयति चन्द्रः उत्पादयति कथम् इति चेत् स्वकिरणैः तन्नाम रावणस्य गृहे स्नानजलनिमित्तम् अन्यत् ट्याप् आवश्यकं नास्ति कथं व्यवस्था अस्ति इति चेत् चन्द्रकान्तशिला सन्ति चन्द्रकान्तशिला निर्मिताः घटाः सन्ति चन्द्रः तदुपरि दृष्टिं करोति चेत् चन्द्रकिरणैः सम्यक् अम्बुधारा जलधारा बहिरागच्छति एवम् आपादयन् कुर्वन् उत्पादयन् सः तदा रावणस्य दृष्टेः पात्रं भवति रावणस्य दृष्टिः कीदृशी इति चेत् 20 विधवीक्षणानि रावणस्य कति नेत्राणि दशमुखः सः अतः तस्य 20 नेत्राणि अतः 20 विधवीक्षणानां 20 विधानि विधाः दृष्टयः भवन्ति तस्य अतः 20 विधवीक्षणानां तानि च वीक्षणानि कीदृशानि इति चेत् प्रसादपिशुनानि पिशुनशब्दस्य दुर्जनः पिशुनः कलह इति एकः अर्थः अस्ति अन्यः अर्थः पिशुनशब्दस्य सूचकः इत्यर्थः रावणस्य अनुग्रहं सूचयति का एषा दृष्टिः ओ बहु समीचीनं कार्यं कृतवान् इति आगत्य किं पृष्ठे आस्फालनं करोति सः एकः क्रमः प्रसादं सूचयति अनुग्रहं सूचयति किन्तु रावणः तथा सर्वं न करोति रावणः किं करोति बहु सन्तोषः भवति इति क्षणमात्रं पश्यति क्षणमात्रं प्रसादपिशूनानाम् अनुग्रहसूचकानां प्रसादपिशूनानाम् इत्यस्य अर्थं लेखितुम् इच्छन्ति चेत् अनुग्रहसूचकानां प्रसादपिशूनानां 20 विधवीक्षणानां तानि च 20 विधवीक्षणानि शुनासीरचिरकाङ्क्षितानां
शुनासीरः नाम देवेन्द्रः। पश्यन्तु, देवेन्द्रः इत्यर्थे कति शब्दाः आगताः? शुनासीरः, देवेन्द्रः। शुनासीरः चिरं काङ्क्षते। किन्निमित्तम्? एकवारं रावणस्य तादृशी दृष्टिः मम उपरि पततु इति चिरं काङ्क्षते, बहुकालात् अपेक्षते, किन्तु सः न प्राप्नोति। चिरकाङ्क्षितानां केन? शुनासीरेण, देवेन्द्रेण बहुकालतः यस्याः दृष्टेः निरीक्षा क्रियते किन्तु न प्राप्नोति, तादृशवीक्षणानां पात्रं भवति। कियत्कालपर्यन्तं? क्षणमात्रम्, एकक्षणं यावत् चन्द्रः पात्रं भवति। तात्पर्यं किमिति चेत्, चन्द्रः रावणस्य स्नाननिमित्तम् अत्यन्तं सुखमयं जलं यद्भवेत् तद् सज्जीकृत्य रावणस्य अनुग्रहस्य पात्रं क्षणमात्रं भवति। ज्ञातं? इदानीं कोऽपि अज्ञातः शब्दः अस्ति वा? आम्, शुनासीरः इन्द्रः, इन्द्रः, देवेन्द्रः एव। तेन चिरकाङ्क्षितानां, ಈ रावणः अत्यन्तम् अनुग्रहदृष्टिं कृतवान् किल चन्द्रस्य उपरि, इन्द्रः मम उपरि सा दृष्टिः भवतु इति चिरकालतः प्रतीक्षां करोति। सः प्रतीक्षां करोति किन्तु तस्य उपरि न पतति। चिरकाङ्क्षितानां 20विधवीक्षणानां पात्रं चन्द्रः भवति, क्षणमात्रं पात्रं भवति। कराभिमर्शात्, अभिमर्शः स्पर्शः, स्पर्शः इत्यर्थः, अभिमर्शः स्पर्शः। चन्द्रः स्वकिरणानां स्पर्शैः अम्बुदाराम् आतनोति, अम्बुदारां कल्पयन्, कल्पयति इत्यत्र आपादयन् इति शब्दः अस्ति। अम्बुदाराम् आपादयन्, जलधाराम् उत्पादयन् चन्द्रः। प्रश्नः अस्ति? पृच्छतु। प्रसादपिशूनानाम् अनुग्रहसूचकानां, रावणः एवं पश्यति चेदेव अनुग्रहं सूचयति। तादृशीनां दृष्टीनाम् अनुग्रहसूचकानां। पृच्छतु भगिनि। 20विधवीक्षणानां, 20 टैप्स्, तस्य 20 नेत्राणि सन्ति किल, अतः 20विधवीक्षणानां क्षणमात्रं पात्रं भवति। ज्ञातम्? इदानीम् एकवारं सर्वैः मिलित्वा पठनीयं, जागरूकतया पठन्तु। एष मृगाङ्कोऽपि मृगयायासपरिश्रान्तिविश्रान्त्यै ससम्भ्रमं न मज्जनपरिवृते मज्जनगृहाभिमुखे दशमुखे तत्रत्यविचित्रतरशातकुम्भस्तम्भाघ्र प्रत्यग्रप्रत्युप्त स्फटिकशिलाशालभञ्जिकापुञ्ज करतलकलितनिजोपलमय। संशय भवतु वा? करतलकलितनिजोपलमय कलशमुखाच्छाच्छाम् अविच्छिन्नधारामम्बुधाराम् निजकराभिमर्शादापादयन् तस्य प्रसादपिशूनानां शुनासीरचिरकाङ्क्षितानां 20विधवीक्षणानां क्षणमात्रं पात्रं भवति। स्पष्टम्? अग्रे गच्छामः। तर्हि एषा कस्य दुरवस्था? चन्द्रस्य दुरवस्था। अग्रे इदानीं वायोः दुरवस्थां वर्णयति। कथमस्ति इति चेत्, तेन पुलस्त्यनन्दनेन संक्रन्दननन्दनात् स्वमन्दिरोद्यानमानीतस्य मन्दारप्रमुखस्य वृन्दारकतरुवृन्दस्य
ಬಂದೀಕೃತ ಸುರಸುಂದರಿ ನಯನೇಂದೀವರದ್ವಂದ್ವಾಚ್ಚ ಕರಾರವಿಂದಕಲಿತ ಕನಕಕಲಶಾಚ್ಚ ಮಂದೋಷ್ಣಂ ಸ್ಯಂದಮಾನೈಃ ಅಂಬುಭಿಃ ಜಂಬಾಲಿತಾಲವಾಲಸ್ಯ ಪಚೇಲಿಮಾನಾಮಪಿ ಕುಸುಮಾನಾಂ ಪತನಭಯಮಾಶಂಕಮಾನಾಃ ಪವಮಾನಾಃ ಪರಿಸ್ಪಂದಿತುಮಪಿ ಪ್ರಭವೋ ನ ಭವಂತಿ. ಅನಂತರಮೇವ ಪದವಿಭಾಗಂ ಕುರ್ಮಃ. ಪ್ರಕೃತಂ ಶೃಣ್ವಂತು ಇದಾनीं ಶಿರೋವೇದನಾ ಉತ್ಪನ್ನ ಕಿಂಚಿತ್ ಕಿಂಚಿತ್ ಆರಬ್ಧ. ಅಸ್ತು. ವಾಯುಃ ಇತ್ಯರ್ಥೆ ಬಹುವಚನ ಪ್ರಯೋಗಂ ವಾಯವಃ. ಸಂಸ್ಕೃತೆ ವಾಯವಃ ಪಂಚಪ್ರಾಣಾಃ ಇತ್ಯಸ್ತಿ किल ಪಂಚವಾಯವಃ ಸಂತಿ. ವಾಯೂನಾಂ ಕಾ ಗತಿಃ ಇತಿ ಚೇತ್ ವಾಯವಃ ಸಮ್ಯಕ್ ಸ್ಪಂದನಂ ಕರ್ತುಮಪಿ ನ ಶಕ್ನುವಂತಿ. किमर्थम् इति चेत् रावणस्य एकः अभ्यासः अस्ति. कुत्रापि सः गच्छति चेत् तत्र उत्कृष्टं किमपि दृष्टं चेत् सः आनयति. गार्डनिङ्ग् अपि रावणः बहु इच्छति स्म. तदर्थं सः स्वर्गलोकं यदा गतवान् आसीत् तत्र इन्द्रस्य नन्दनं गतवान् आसीत्. नन्दनम् इन्द्रस्य उद्यानमस्ति. नन्दनं यदा दृष्टवान् तत्र सुन्दराणि पुष्पाणि यत्र भवन्ति तादृशवृक्षान् सः उत्पाट्य स्वभवनम् आनीतवान् अस्ति. मन्दार प्रमुखाः देववृक्षाः ये सन्ति तानि सस्यानि सः स्वमन्दिरस्य उद्यानं प्रति आनीतवान् अस्ति. स्वमन्दिरम् आनयति, भिन्नभिन्नानि सस्यानि आनीय अस्माकं गृहे गार्डन् कृत्वा वयं स्थापयामः. वयं बहिः गच्छामः, रक्षणार्थं का व्यवस्था? जलसेचनार्थं व्यवस्था करणीया किल. तदर्थमपि रावणः व्यवस्थां कृतवान् अस्ति. काः आनीतवान् अस्ति इति चेत् सुरसुन्दरीः आनीतवान् अस्ति. स्वर्गलोकं गत्वा तत्रत्याः देव्यः याः सन्ति सुरसुन्दर्यः ताः बन्धिनीः कृत्वा आनीताः सन्ति. गृहीत्वा बन्धनं कृत्वा ताः अत्र आनीताः सन्ति. तासां रावणस्य गृहे किं कार्यमिति चेत् सस्यानां जलसेचनं कार्यं. किं करणीयमिति चेत् सस्यानां जलं दातव्यमस्ति. कीदृशं जलम्? उष्णजलं न. सस्यानाम् उष्णजलं सिञ्चति वा कोऽपि? शीतलं जलं दातव्यं. किन्तु यदा शीतलं जलं श्रावयन्ति तस्मिन् समये तासां देवलोकस्य स्मरणेन दुःखं भवति. अतः तासां नेत्राभ्याम् उष्णजलमपि पतति. अतः शीतजलम् उष्णजलम् एतद्वयमपि तत्र पतति. कुत्र इति चेत् रावणस्य उद्यानं यदस्ति तत्र आलवालं यदस्ति. आलवालं नाम सस्यं स्थापयित्वा किञ्चित् पार्श्वे स्थलं कल्पयामः किल, गर्तमिव, तद् आलवालम् इति कथ्यते. तत्सर्वमपि एतादृशजलेन पङ्किलं जातमस्ति. एवं ताः तत्र कुर्वत्यः सन्ति. तेन तानि सस्यानि प्रवृद्धानि. अनन्तरं तत्र पुष्पाणि उत्पन्नानि. पुष्पाणि सम्यक् प्रवर्धन्ते. दिनद्वयं तिष्ठन्ति. तदनन्तरम् इदानीं पुष्पाणि विकसितानि सन्ति, पतनोन्मुखानि सन्ति. पतितुं सद्धानि. अकस्मात् किञ्चित् कम्पयति चेत् पुष्पं पतति. पुष्पं पतति चेत् रावणस्य आगमनसमये पुष्पं पतति चेत् रावणस्य कोपः भवति. अतः पुष्पं पतति न पतेत् इति कृत्वा वायुः अपि सम्यक् न प्रचरति तत्र. यदि वेगेन वायुः वाति पुष्पाणि पतन्ति. पुष्पाणि पतन्ति चेत् रावणस्य आगमने पुष्पाणि न वदन्ति चेत् तस्य कोपः भवति. अतः तदर्थं पतनं भवेत् इति भीत्या एते पवमानाः स्पन्दितुमपि न शक्नुवन्ति. अतः वायुना एषा दुर्गतिः आगता अस्ति. तस्य वर्णनम् अत्र कृतमस्ति. पश्यन्तु. तेन पुलस्त्यनन्दनेन, रावणस्य पिता पुलस्त्यः, पुलस्त्यवंशे एकः विश्रवाः इति भवति, तस्य पुत्रः विश्रवसः पुत्रः, तथापि पुलस्त्यनन्दनः पौलस्त्यः रावणः. अतः पुलस्त्यनन्दनेन नाम रावणेन
ಸಂಕ್ರಂದನನಂದನಾತ್. ಸಂಕ್ರಂದನ ಶಬ್ದ ಪೂರ್ವಮಾಗತಃ ಸ್ಮರಂತಿ ವಾ? ಇಂದ್ರಃ. ಸಂಕ್ರಂದನಸ್ಯ ನಂದನಾತ್. ಇಂದ್ರಸ್ಯ ಗಾರ್ಡನ್ ಯದಸ್ತಿ ತಸ್ಯೇವ ನಂದನಂ ಇತಿ ನಾಮ. ಸಂಕ್ರಂದನ ನಂದನಾತ್ ದೇವೇಂದ್ರಸ್ಯ ಉದ್ಯಾನಾತ್ ಸ್ವಮಂದಿರ ಉದ್ಯಾನಂ ಆನೀತಸ್ಯ. ಸ್ವಸ್ಯ ಮಂದಿರೆ ಏಕಂ ಉದ್ಯಾನಂ ಅಸ್ತಿ, ತದುದ್ಯಾನಂ ಪ್ರತಿ ಸಹ ಆನೀತವಾನ್. ನಂದನಾತ್ ಸ್ವಮಂದಿರ ಉದ್ಯಾನಂ ಪ್ರತಿ ಆನೀತಸ್ಯ ಕಿಮ್ ಆನೀತವಾನ್ ಅಸ್ತಿ? ತರುವೃಂದಂ ಆನೀತವಾನ್ ಅಸ್ತಿ. ತರುವೃಂದಃ ವೃಕ್ಷಸಮೂಹಃ. ತರುಃ ವೃಕ್ಷಃ, ತರುವೃಂದಂ ಆನೀತವಾನ್ ಅಸ್ತಿ. के वृक्षाः सन्ति इति चेत् मन्दारप्रमुखाः, मन्दार इत्यादयः. मन्दारप्रमुखाः वृन्दारकतरवः देववृक्षाः. मन्दारशब्दं प्रयुक्तवान् कविः, तादृशमेव शब्दमिच्छति. अतः किं कृतवान्? वृन्दारक. मन्दारप्रमुखस्य वृन्दारक तरुवृन्दस्य, पुनः तरुसमूहस्य इति वक्तुं शक्नोति आसीत्. तादृशमेव शब्दं ಮಂದಾರಪ್ರಮುಖ ವೃಂದಾರಕ ತರುವೃಂದಸ್ಯ, ವೃಂದಾರಕವೃಕ್ಷಸಮೂಹಸ್ಯ ದೇವವೃಕ್ಷಸಮೂಹಸ್ಯ. ಅನಂತರಂ ಬಂದೀಕೃತಸುರಸುಂದರೀ ನಯನೇಂದೀವರದ್ವಂದ್ವಾಚ್ಚ करारविन्दकलितकनककलशाच्च ताः जलम् अर्पयन्ति. तदर्थं कीदृशाः कलाः कलशाः इति चेत् सुवर्णकलशाः, करतलकलिताः कनककलशाः. सुवर्णकलशान् स्वीकृत्य उद्याने जलसेचनं कुर्वन्ति. उद्याने जलसेचनं कर्तुं सुवर्णस्य घटाः. कीदृशाः इति चेत् सुवर्णमयाः घटाः. काः जलसेचनं कुर्वन्ति इति चेत् सुरसुन्दर्यः. ताः कुतः आनीताः इति चेत् स्वर्गलोकात् आनीताः. कथम् आनीताः? बन्दीकृताः. बन्दीकृताः ज्ञायते किल? बन्दीकृताः याः सुरसुन्दर्यः सन्ति तासां नयनद्वन्द्वात् नेत्रयुगलात्. ज्ञातं वा? दुःखं भवति. सुरसुन्दर्यः याः सन्ति तासां नयन इन्दीवरात्. इन्दीवरं कमलं, कमलसदृशं सुन्दरं नेत्रम्. अतः नयनेन्दीवरद्वन्द्वात्. कति नेत्राणि? द्वन्द्वं, नेत्रद्वयं. तस्मात् इन्दीवरद्वन्द्वात् एकं. द्वितीयं करारविन्दकलितकनककलशाच्च मन्दोष्णं. तज्जलं मन्दोष्णं कथं जातमस्ति इति चेत् करारविन्दे कलितं. करारविन्दे अरविन्दसदृशः हस्तः, करारविन्दं तत्र कलितं गृहीतम् इत्यर्थः. करारविन्दे स्थितं किमस्ति? कनककलशः अस्ति. कनककलशादपि जलमागच्छति, नेत्राभ्यामपि जलमागच्छति. तस्मात् कारणात् तज्जलं कीदृशमस्ति इति चेत् मन्दोष्णं, किञ्चिदुष्णं. बहु उष्णमस्ति चेत् दहति. सस्यानाम् उष्णजलसेचनं कदापि न कुर्वन्ति. अतः मन्दोष्णं, कोष्णं कवोष्णं मन्दोष्णम् इति शब्दप्रयोगः अस्ति. स्नानार्थम् उष्णजलम् आवश्यकं, किन्तु दक्षिणकन्नडे अत्र उष्णजलम् इत्युक्ते कदुष्णं, किञ्चित् उष्णम् आवश्यकं. सर्वथा शीतलमपि कष्टमेव अत्र. अतः कदुष्णं नाम मन्दोष्णं, किञ्चिदुष्णमस्ति. कथम् उष्णता आगता इति चेत् कनककलशात् जलमेव अस्ति, किन्तु नेत्राभ्याम् इदानीम् उष्णजलं बहिरागच्छति. तस्य स्पर्शात् मन्दोष्णमस्ति. अतः बन्दीकृतसुरसुन्दरी नयनेन्दीवरद्वन्द्वात् करारविन्दकलितकनककलशाच्च मन्दोष्णं स्यन्दन्ते. स्यन्दमानैः निस्सरद्भिः इत्यर्थः. स्यन्दमानैः अम्बुभिः. अम्बुभिः जलैः. संस्कृते एतानि जलानि इति वदन्ति. अस्माकं भाषायां तथा प्रयोगः नास्ति. पानी इति वदामः, एकवचनमेव. जलानि इति न वदामः सामान्यतः, न वा? किन्तु संस्कृते प्रयोगः अस्ति. तादृशैः जलैः अम्बुभिः जम्बालित आलवालस्य. आलवालः इत्युक्ते कन्नडभाषायां पाति इति वदन्ति. भवतां भाषायां किं वक्तव्यं न जानामि. तदेव आलवालमस्ति. तत्सर्वं जम्बालितं.
जम्बालितं नाम आलवालम् आलवालम् आलवालं तद् कीदृशं जातमस्ति जम्बालितं जम्बालितं नाम पङ्किलं पङ्कसहितं पङ्किलं जातमस्ति इदानीं भूमौ वृष्टिः भवति चेत् मार्गः कीदृशः भवति पङ्किलः पङ्कः भवति सर्वत्र तद् पङ्किलं जम्बालितं भगिनी भवत्याः भाषायां किं वक्तव्यं केसरागिद्दु इति कन्नडभाषायां तादृशी अस्ति जम्बालितमस्ति आलवालं सस्यस्य आलवालं सर्वमस्ति इदानीं जम्बालितमस्ति पङ्कसहितं जातमस्ति पङ्कमयं जातमस्ति अतः जम्बालितालवालस्य तावत्पर्यन्तम् अर्थः गृहीतो वा एतावदर्थं गृह्णन्तु रावणः सस्यानि आनीतवान् आरोपितवान् रक्षणार्थं सुरसुन्दरीः नियुक्तवान् सुरसुन्दर्यः कनककलशं स्वीकृत्य जलं पातयन्ति नेत्राभ्यां जलमपि पतति तेन जलेन आलवालं सर्वमपि पङ्किलं जातमस्ति तादृशस्य पचेलिमानामपि कुसुमानां तत्र यानि कुसुमानि विकसितानि सन्ति तानि पचेलिमानि सन्ति पचेलिमानि इति एकः विशिष्टः शब्दः पचेलिमानां नाम पतनोन्मुखानाम् इदानीं पतनं भवति सा स्थितिरस्ति पचेलिमानाम् इत्युक्ते पतन उन्मुखानि इदानीम् एवमस्ति अहं स्थापयामि चेत् इदानीं पतति किल पतति पतितमेव इदानीं पचेलिमं नाम पतनोन्मुखं पतनार्थं सज्जमस्ति पुष्पाणि विकसितानि विकासानन्तरम् एकदिनं तिष्ठन्ति पुष्पं पुष्पाणि तिष्ठन्ति अनन्तरं पतन्ति अतः पतनोन्मुखाः सन्ति तादृशानां पचेलिमानामपि कुसुमानां पतनभयम् आशङ्कमानः किञ्चित् वायुः वाति चेत् पतनं भवति इति भयं चिन्तयन् आशङ्कमानः शङ्कते सः आशङ्कमानाः के एते उपवमानाः परिस्पन्दितुमपि सम्यक् स्पन्दितुमपि प्रभवः समर्थाः न भवन्ति अतः वायवः अपि यथेच्छं तत्र सञ्चरितुमपि न शक्नुवन्ति वायूनामपि सञ्चारणे अत्यन्तं क्लेशः एर् कण्डीषन्ड् एव किन्तु कीदृश कण्डीषन् इति चेत् प्रसारः न भवेत् इति भयं तथा इदानीं कण्डीषन् अस्ति तथा अतः तेषां वायूनामपि इदानीम् अत्यन्तं परिस्थितिः कठिना अस्ति इति ज्ञातं कोऽपि शब्दः अज्ञातः अस्ति वा पृच्छतु भगिनि वृन्दारकः देवतं वृन्दारकं दैवतानि देवाः इत्यर्थः वृन्दारकाः तरवः वृन्दारकाणां तरवः देवानां वृक्षाः इत्युक्ते पारिजातं मन्दारादिकं सर्वं देवलोके आसन् इदानीं भूलोके पारिजातवृक्षमिति वयं वदामः किन्तु देवतरवः न परिस्पन्दितुं स्पन्दः शेक् भवितुं परिस्पन्दितुं स्पन्दितुमपि न शक्नुवन्ति आलवालम् इत्युक्ते भगिनी भवत्याः भाषायां शब्दं वदतु आलवालं पङ्किलं नाम पङ्कसहितं पङ्कमयं कट्टे अल्ल ಕೆಸರಾಗಿದೆ ಅಂತ आलवालं कट्टे इव जलं तत्र स्थातुं स्थलं भवति जलं तिष्ठति तादृशं स्थलम् आलवालं स्यन्दमानैः स्रवद्भिः घटम् एवं करोति सा गृह्णाति तदा जलम् इतः अत्र स्यन्दते तादृशैः जलैः स्यन्दमानैः जलैः अम्बुभिः इत्यस्ति जलैः निस्सरद्भिः जलैः स्यन्दमानैः स्यन्दते इति आत्मनेपदिरूपम् अतः शानच प्रत्ययान्तरूपं स्यन्दमानैः वदामि पाति इति गिडಗಳ पाति इति वदामः पचलिमा एक विशिष्टशब्दः भगिनी पचेलिमा नाम पतनोन्मुखम् इत्युक्ते पतितुं सिद्धमस्ति पुष्पम् एकदिनानन्तरं पतति पतितुं सिद्धमस्ति किञ्चित् टच् करोति चेत् स्पृशति पतति
तादृशस्थितौ अस्ति पचेलिमानि पुष्पाणि जम्बालितं पङ्किलस्य तदेव वक्तव्यं चिक्ला जातमस्ति इतोपि स्पष्टता अपेक्षिता वा मंदोष्णं जलमस्ति कनककलशात् पतितं जलमपि नेत्राभ्यां पतितम् उष्णं जलमपि तेन तद् पङ्किलम् अस्ति अग्रे अन्यः शब्दः अस्ति कोऽपि अज्ञातः नास्ति तर्हि एकवारं पठामः तेन पुलस्त्यनन्दनेन संक्रन्दननन्दनात् स्वमन्दिरोद्यानमानीतस्य मन्दारप्रमुखस्य वृन्दारकतरुवृन्दस्य बन्दीकृतसुरसुन्दरी नयनेन्दीवरद्वन्द्वाच्च करारविन्दकलितकनककलशाच्च कनककलशाच्च कनककलशात् च कनककलशाच्च इति भवति मन्दोष्णं स्यन्दमानैः अम्बुभिर्जम्बालितालवालस्य पचेलिमानामपि कुसुमानां पतनभयमाशङ्कमानाः पवमानाः परिस्पन्दितुमपि प्रभवो न भवन्ति समापनीयं भगिनी किञ्चित् शक्यते समापनीयं किञ्चित् कर्तुं एकं पुनः एकं कुर्मः पुनः एकमेव सर्वेषां विषये न वदति इदानीं सूर्यस्य विषये अभवत् चन्द्रस्य विषये अभवत् अनन्तरं वायोः विषये अभवत् इतः परम् अग्निविषये वदति एतेऽपि पावकाः रूढिशङ्कावहां हुतवहाख्यां वहन्तः तद्गृहे गार्हपत्यपुरोगाः पौरोगवधुरं दधते इदानीम् अग्नीनाम् अग्निः अपि बहुवचने वदन् अस्ति अग्नयः त्रयः अग्नयः इति प्रसिद्धिः गार्हपत्यः अग्निः दक्षिणाग्निः आहवनीयः अग्निः इति त्रयः अग्नयः भवन्ति गार्हपत्यः अग्निः नाम गृहपतिः गृहस्थः यम् अग्निं गृहे संस्थापयति सर्वदा पूजयति सः अग्निः गार्हपत्यः अग्निः आहवनीयः नाम यत्र हवनं क्रियते होमादिकं क्रियते तदर्थम् उपयुज्यमानः अग्निः आहवनीयः गार्हपत्यः आहवनीयः तृतीयः अग्निः अस्ति दक्षिणाग्निः शवदहनादिनिमित्तम् उपयुज्यते सोऽपि अग्निरेव सः अग्निः अस्ति दक्षिणाग्निः इति अतः अग्नयः त्रिविधाः गार्हपत्यः आहवनीयः दक्षिणाग्निः एवं त्रयः अग्नयः सन्ति इदानीं रावणस्य गृहे अग्नयः सन्ति कति सन्ति त्रयः अपि सन्ति किन्तु तेषां सर्वेषाम् इदानीं कार्यं नास्ति किं कार्यं गृहपतिः रक्षति
प्रथमं गार्हपत्य अग्निः इत्यस्ति, तादृशः एकः अग्निः अस्ति। अन्यानि नामानि तस्य केवलं नाममात्रं। किमर्थम् इति चेत् दक्षिणाग्निः कुत्र उपयुज्यते? कोऽपि मरणं भवति चेत् रावणस्य राक्षसाः मृताः एव न भवन्ति, अतः तस्य कार्यं नास्ति। अन्यः अग्निः आहवनीयः होमादिकं भवति चेत् तत्र उपयुज्यते। होमादिकं देवानां निमित्तं क्रियते, तद् न क्रियते एव, अतः तदपि नास्ति। अतः अग्नेः किं कार्यम् इति चेत् रावणस्य गृहे सः पाचकस्य कार्यं करोति। पौरोगवधरं नाम पाचकस्य कार्यम् इत्यर्थः। पौरोगवधरं सः इदानीं दधते सः पौरोगवधुरं पाचकस्य भारं सः निर्वहन् अस्ति। बहुवचनं वदन् अस्ति इदानीम्। एतेपि पावकाः अग्नयः, एते अग्नयः अपि तेषां के अग्नयः इति चेत् गार्हपत्यपुरोगाः, गार्हपत्यप्रमुखाः। पुरोगः नाम प्रमुखाः, गार्हपत्यप्रमुखाः नाम अन्ये के इति चेत् आहवनीयः दक्षिणाग्निः। अतः गार्हपत्यपुरोगाः नाम एते त्रयः अग्नयः, गार्हपत्यः, आहवनीयः, अनन्तरं दक्षिणाग्निः। एते त्रयः अपि तेषाम् अन्यदेकं नाम अस्ति, हुतवहः इति नाम अस्ति। अग्नेः अन्यदेकं नाम किमिति चेत् हुतवहः इति नाम। कः अर्थः इति चेत् हुतं वहति। वयम् अग्नौ किमपि हवनं कुर्मः चेत्, अत्र यज्ञाः भवन्ति किल, मध्ये मध्ये किमपि वयं हवनं कुर्मः, हुतं कुर्मः चेत् तद् वहन्ति, कुत्र देवानां निमित्तं सम्यक् नीत्वा यच्छन्ति इति। हुतं वहन्ति इति हुतवहाः। अतः अग्नीनां हुतवः इति नाम अस्ति किल, तत् रूढिशङ्कावहां, रूढ्य तद् नाम केवलमस्ति। रूढिशङ्कया तद् नाम आवहन्ति, वहन्ति, गृह्णन्ति, धरन्ति, केवलं रूढ्य, रूढिशङ्कया। इत्युक्ते अग्निः नाम हुतवहः इति नाम अस्ति, आगतमस्ति, तस्मात् कारणात् हुतवहः इति वदन्ति। किन्तु अयं न हुतवहः, हुतं न वहति एयं। किमर्थं? हवनमेव न भवति, कुतः हुतं वहति? अतः केवलं रूढिशङ्कया तद् नाम आवहति। अतः हुतवहाख्यां रूढिशङ्कावहां, रूढिशङ्कया वहतां किं हुतवः इति नाम वहन्तः, तादृशं नाम वहन्तः। तद्गृहे, रावणस्य गृहे पौरोगवधुरं, पाचकस्य कार्यभारं, पौरोगवधुरम् इत्युक्ते रावणस्य गृहे अग्नीनां किं कार्यम् इति चेत् पाकनिमित्तं पक्वं करणीयं, तद् कार्यं। पौरोगवधुरं केवलं दधते, अग्नीनाम् अन्यत् कार्यमेव नास्ति। अन्वयं पश्यन्तु। एतेपि पावकाः, के पावकाः इति चेत् गार्हपत्यपुरोगाः पावकाः, गार्हपत्यप्रमुखाः पावकाः, रूढिशङ्कावहां हुतवहाख्यां वहन्तः। हुतवः नामकं, हुतवः इति नाम वहन्ति। कथं? रूढिशङ्कया, रूढ्या आगतमस्ति, तस्मात् कारणात् रूढिशङ्कया आगतं तद् नाम हुतवः इति नाम वहन्तः। तद्गृहे, रावणस्य गृहे पौरोगवधरं, पाकशालाध्यक्षस्य पदवीं, पौरोगवः इत्यस्य पाकशालाध्यक्षः इति नाम। पाचकः केवलं न, पाकशालाध्यक्षः। अत्र पौरोगवः कः अस्ति इति महोदयं पृच्छामि चेत् वदेत् कदाचित्। पाकशालायां प्रमुखः एकः भवति। अतः अग्नीनां किं कार्यमिति चेत् पाकशाला प्रमुखः, तस्य धुरं कार्यभारं पौरोगवधुरं दधते। दधते बहुवचनं, दत्ते, दधाते, दधते इति बहुवचनं रूपमस्ति। वहन्ति इति तात्पर्यं। पाकशालाध्यक्षस्य पदवीं वहन्ति, धरन्ति इति तात्पर्यं। भारं, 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 कार्यभारम् इति वदामः किल। किं कार्यभारं निर्वहति इति चेत् पौरोगवकार्यस्य भारं वहन्ति। धुरं, धूः, धुरौ, धुरः, भारः इत्यर्थः। अतः अग्नीनाम् इदानीं पाकशालायामेव वासः, एषा स्थितिरस्ति। सर्वत्रापि एते पावकाः इति एकैकं दर्शयित्वा वदन्तः सन्ति। एषः चन्द्रः, एषः सूर्यः, एषः अग्निः, अनन्तरं एषः ब्रह्मा एवं कृतवान्, सर्वं कम्प्लेण्ट्।
ಬಾಲಾಃ ಯಥಾ ಪುರತಃ ವದಂತಿ ಏಷ ಏವಂ ಕೃತವಾನ್ ಇತಿ ಏವಂ ವದಂತಃ ಸಂತಿ. ಸ್ಪಷ್ಟಮಭವತ್. ಏಕವಾರಂ ಪಠಾಮಃ. ಏತೇಪಿ ಪಾವಕಾಃ ರೂಢಿಶಂಕಾವಹಾಂ ಹುತವಹಾಖ್ಯಾಂ ವಹಂತಃ ತದ್ಗೃಹೇ ಗಾರ್ಹಪತ್ಯಪುರೋಗಾಃ ಪೌರೋಗವಧುರಂ ದಧತೆ ಕಿಂ ಬಹುನಾ. ಬಹು ಉಕ್ತ್ವಾ ಕಿಂ ಪ್ರಯೋಜನಂ. ಅನ್ಯೇಷಾಂ ಏಕೈಕಸ್ಯಾಪಿ ವಿವರಣಂ ಕರ್ತುಂ ಶಕ್ಯತೆ, ಕಿಂತು ಸಮಯ ಅಭವತ್, ಅತಃ ಸಮಾಪಯಾಮಃ.